ॐ श्री ज्योतिर्मयै नमः। ॐ ज्योतिरूपिण्यै नमः। ॐ भक्तप्रियायै नमः। ॐ भक्तवत्सलायै नमः। ॐ त्रैलोक्यपालिन्यै नमः। ॐ त्रयमूर्तिजनन्यै नमः। ॐ त्रिकालपूजनीयै नमः। ॐ ज्वालायै नमः। ॐ ज्वालारूपिण्यै नमः। ॐ ज्वालामालिन्यै नमः। ॐ ज्वालामुख्यै नमः। ॐ अग्निस्वरूपिण्यै नमः। ॐ अग्निवस्त्रायै नमः। ॐ अग्निरूपिण्यै नमः। ॐ अग्निस्वाहायै नमः। ॐ अभयप्रदायै नमः। ॐ सौम्यायै नमः। ॐ शक्त्यै नमः। ॐ शक्तिप्रदायै नमः। ॐ शक्तिस्वरूपिण्यै नमः। ॐ शक्तमानसायै नमः। ॐ दानवान्तकायै नमः। ॐ दैत्यकुलनाशनायै नमः। ॐ भक्तकुलोद्धारायै नमः। ॐ व्याघ्रवाहनायै नमः। ॐ असुरभञ्जनायै नमः। ॐ ओङ्कारनादसन्नुतायै नमः। ॐ ओङ्कारिण्यै नमः। ॐ ओङ्कारबीजसमुद्भावयै नमः। ॐ हरिहरब्रह्मादिजन्मकारणयै नमः। ॐ अविनाशयै नमः। ॐ अगनाशिन्यै नमः। ॐ अनुपमलीलविग्रहायै नमः। ॐ अजेयायै नमः। ॐ सर्वप्रियायै नमः। ॐ मातृस्वरूपिण्यै नमः। ॐ मातृकाक्षरूपिण्यै नमः। ॐ अप्रतिमायै नमः। ॐ निराकारमयायै नमः। ॐ विकाररूपिण्यै नमः। ॐ साकाररूपिण्यै नमः। ॐ अग्निमण्डलमण्डितायै नमः। ॐ विद्याप्रदायै नमः। ॐ सुरासुरनरपूजितायै नमः। ॐ वारिरूपिण्यै नमः। ॐ भवभीतिहारिण्यै नमः। ॐ सुखप्रदायै नमः। ॐ दुःखनिवारणायै नमः। ॐ करुणाङ्कुर्यै नमः। ॐ सृष्टिस्थितिलयकारिण्यै नमः। ॐ जगज्जनन्यै नमः। ॐ विशालनेत्रायै नमः। ॐ श्रीशक्तिपीठनिवासिन्यै नमः। ॐ सर्वशक्तिसमन्वितायै नमः। ॐ भाग्यदायिन्यै नमः। ॐ अन्नपूर्णायै नमः। ॐ दुर्गमहाकाळ्यै नमः। ॐ महाकाल्यै नमः। ॐ दुर्गतिनाशिन्यै नमः। ॐ दुर्जननाशनायै नमः। ॐ पराशक्त्यै नमः। ॐ कालिकाम्बायै नमः। ॐ कराळदंष्ट्रे नमः। ॐ कराळरूपायै नमः। ॐ कराळवदनायै नमः। ॐ नित्यपूजितायै नमः। ॐ काळरूपिण्यै नमः। ॐ काळभैरव्यै नमः। ॐ काळरात्र्यै नमः। ॐ कदम्बवनवासिन्यै नमः। ॐ प्रकृतिप्रियायै नमः। ॐ रक्तप्रियायै नमः। ॐ करुणलोचनायै नमः। ॐ भीमगात्रायै नमः। ॐ दैत्यरूपिण्यै नमः। ॐ खड्गहस्तायै नमः। ॐ शूलपाण्यै नमः। ॐ पाशाङ्कुशधारिण्यै नमः। ॐ निद्रालोचनायै नमः। ॐ त्रिनेत्रायै नमः। ॐ सङ्गीतरसिकायै नमः। ॐ साहित्यप्रियायै नमः। ॐ सप्तस्वरप्रियायै नमः। ॐ सप्तशतिलालिन्यै नमः। ॐ भस्मार्चितप्रियायै नमः। ॐ कुङ्कुमार्चनप्रियायै नमः। ॐ मात्रे नमः। ॐ मायारूपिण्यै नमः। ॐ मङ्गलरूपिण्यै नमः। ॐ श्रीकर्यै नमः। ॐ श्रीशार्चितायै नमः। ॐ आश्रितजनवत्सलायै नमः। ॐ वासव्यै नमः। ॐ करुणावारिदे नमः। ॐ आदिमाये नमः। ॐ महामायै नमः। ॐ पुष्पालङ्कारशोभितायै नमः। ॐ लोकजनहितायै नमः। ॐ नित्यसञ्चारिणे नमः। ॐ सहस्रवदनायै नमः। ॐ सन्तानप्रदायै नमः। ॐ सर्पभूषिणे नमः। ॐ प्रियवदनायै नमः। ॐ क्षिप्रप्रसादिन्यै नमः। ॐ कलियुगवरदायै नमः। ॐ वरभूषिणे नमः। ॐ शीघ्रफलप्रदायै नमः। ॐ ज्योतिर्मातृस्वरूपिण्यै नमः। ॐ सत्यायै नमः। ॐ नित्यनाशिन्यै नमः। ॐ अरुणकिरणार्चितायै नमः। ॐ प्रेममूर्तये नमः। ॐ रुधिरवर्णायै नमः। ॐ रुधिरप्रियायै नमः। ॐ श्मशानभैरव्यै नमः। ॐ निशारूपिण्यै नमः। ॐ भीकर्यै नमः। ॐ भुवनेश्वर्यै नमः। ॐ प्रीतिपुष्करण्यै नमः। ॐ निरञ्जनायै नमः। ॐ प्रणवस्वरूपिण्यै नमः। ॐ ओङ्कारेश्वर्यै नमः। ॐ जलजभवार्चितायै नमः। ॐ श्रीपीठपुरनिलये नमः। ॐ कूलदैत्यहारिण्यै नमः। ॐ खळकुलमर्दिन्यै नमः। ॐ वरभूषिण्यै नमः। ॐ भादनिवारण्यै नमः। ॐ नादमोदिन्यै नमः। ॐ विश्वरञ्जिन्यै नमः। ॐ विद्वन्मनोरञ्जिन्यै नमः। ॐ नीलवर्णायै नमः। ॐ रक्ताक्ष्यै नमः। ॐ कामाक्ष्यै नमः। ॐ भद्रकाल्यै नमः। ॐ कंकाळ्यै नमः। ॐ कालरौद्रे नमः। ॐ कपालिन्यै नमः। ॐ भैरव्यै नमः। ॐ अघोरकारुण्यायै नमः। ॐ कल्याण्यै नमः। ॐ घोरधृते नमः। ॐ चामुण्ड्यायै नमः। ॐ चामुण्डासुरसूदनायै नमः। ॐ जगद्हितायै नमः। ॐ कुजवारप्रियायै नमः। ॐ तन्त्रमूर्त्यै नमः। ॐ जगज्ज्योत्यै नमः। ॐ कालवर्णे नमः। ॐ मानसवेगायै नमः। ॐ धूमावत्यै नमः। ॐ शक्तिदुर्गायै नमः। ॐ शक्तिमात्रे नमः। ॐ कालीशक्त्यै नमः। ॐ भक्तमानसवासिन्यै नमः। ॐ शरणागतपालिने नमः। ॐ निर्भीतयै नमः। ॐ पापविमोचनायै नमः। ॐ पुण्यायै नमः। ॐ पुण्यप्रदे नमः। ॐ पुण्यमूर्तये नमः। ॐ गङ्गायै नमः। ॐ निर्मलायै नमः। ॐ भीतिदायकायै नमः। ॐ योगनिद्रायै नमः। ॐ प्रेमपूरितायै नमः। ॐ चञ्चलायै नमः। ॐ अचलायै नमः। ॐ प्रमुखायै नमः। ॐ विमुखायै नमः। ॐ शङ्खनादप्रियायै नमः। ॐ करवीरपुष्पार्चितायै नमः। ॐ दिनकरकोटिप्रकाशयै नमः। ॐ शेषायै नमः। ॐ सशेषायै नमः। ॐ कामाङ्कुरायै नमः। ॐ भोगप्रदे नमः। ॐ श्मशानवासिन्यै नमः। ॐ भक्तहृदयविराजितायै नमः। ॐ ह्रीङ्कार्यै नमः। ॐ क्लीङ्कार्यै नमः। ॐ हैङ्कर्यै नमः। ॐ विज्ञानायै नमः। ॐ सुज्ञानायै नमः। ॐ तिमिरान्धकारदूरे नमः। ॐ श्रीशसंसेवितायै नमः। ॐ कन्निकपरमेश्वर्यै नमः। ॐ दुर्गापरमेश्वर्यै नमः। ॐ राशिचक्रपालिने नमः। ॐ अमावास्यप्रियायै नमः। ॐ संक्रमणपूजितायै नमः। ॐ रक्ततिलकायै नमः। ॐ रजतपीठवासिन्यै नमः। ॐ हनुमत्समेतायै नमः। ॐ उमामहेश्वर्यै नमः। ॐ षोडशदीपार्चितायै नमः। ॐ पीडहारिण्यै नमः। ॐ पवित्र्यै नमः। ॐ कलशपूजितायै नमः। ॐ मङ्गलकारिण्यै नमः। ॐ पञ्चभूतात्मिकायै नमः। ॐ शुद्धात्मयायै नमः। ॐ सर्वात्मानुबन्धे नमः। ॐ नादमयायै नमः। ॐ अम्बरवस्त्रायै नमः। ॐ धरण्यै नमः। ॐ महामात्रे नमः। ॐ चतुर्युगवन्दिते नमः। ॐ चतुर्वेदपूज्ये नमः। ॐ चतुर्वर्णपालये नमः। ॐ सप्तस्वरप्रिये नमः। ॐ मनुकुलोद्धारे नमः। ॐ करुणालयायै नमः। ॐ बायारुपुरवासिन्यै नमः। ॐ प्रज्ञायै नमः। ॐ सूक्ष्मनेत्रे नमः। ॐ ज्ञानदायिन्यै नमः। ॐ क्षात्रतेजसे नमः। ॐ गुणातीतायै नमः। ॐ गुरुस्वरूपिण्यै नमः। ॐ गुह्यायै नमः। ॐ नादायै नमः। ॐ नादात्मिकायै नमः। ॐ वाण्यै नमः। ॐ कोकिलवाण्यै नमः। ॐ सिद्धिप्रदे नमः। ॐ स्थितप्रज्ञायै नमः। ॐ कमललोचनायै नमः। ॐ कमलदलार्चितायै नमः। ॐ कमलवासिन्यै नमः। ॐ कमलप्रियायै नमः। ॐ केसरिवाहनायै नमः। पर्वताग्रस्थितायै नमः। ॐ पर्वतवासिन्यै नमः। ॐ भवान्यै नमः। ॐ भयदूरिण्यै नमः। ॐ भार्गवै नमः। ॐ दर्पविनाशिन्यै नमः। ॐ दानहस्ते नमः। ॐ दयापूर्णे नमः। ॐ ध्यानस्थिते नमः। ॐ हरार्चितायै नमः। ॐ चन्दनलेपितायै नमः। ॐ किस्कार्चितायै नमः। ॐ किस्करनेत्रायै नमः। ॐ प्रकृते नमः। ॐ पावनायै नमः। ॐ व्योममार्गायै नमः। ॐ वाममार्गनाशिन्यै नमः। ॐ ज्ञानपूर्णे नमः। ॐ ब्रह्मचारिण्यै नमः। ॐ भ्रामर्यै नमः। ॐ गानविलोलायै नमः। ॐ गीतप्रियायै नमः। ॐ शङ्करार्चितायै नमः। ॐ ज्ञानसमुद्रिणे नमः। ॐ देवेन्द्रादिसुरवन्दितायै नमः। ॐ कश्यपादिमुनिवन्दितायै नमः। ॐ वैरागिण्यै नमः। ॐ हिरण्यवर्णायै नमः। ॐ हिरण्यरेतसे नमः। ॐ सूर्यकोटिकिरणायै नमः। ॐ सुजनपोषिण्यै नमः। ॐ अष्टभुजायै नमः। ॐ अष्टैश्वर्यै नमः। ॐ विशालहस्ते नमः। ॐ नवनिधिकैश्वर्यै नमः। ॐ नवदुर्गायै नमः। ॐ नवरूपिण्यै नमः। ॐ दशभुजान्त्रिलोचनायै नमः। ॐ ओङ्कारप्रियायै नमः। ॐ राजराजेश्वर्यै नमः। ॐ अज्ञाननिवारिण्यै नमः। ॐ गन्धर्वसंसेवितायै नमः। ॐ हंसकीरवाण्यै नमः। ॐ ललितायै नमः। ॐ लोकललितायै नमः। ॐ भक्ताभीष्टदायिन्यै नमः। ॐ रक्तनेत्रे नमः। ॐ मृत्युरूपिण्यै नमः। ॐ मृत्युदूरिण्यै नमः। ॐ अपमृत्युनिवारिण्यै नमः। ॐ स्तोत्रप्रियायै नमः। ॐ स्थूलरूपायै नमः। ॐ सूक्ष्मरूपायै नमः। ॐ पृथ्वीधारिण्यै नमः। ॐ नवग्रहपालिन्यै नमः। ॐ नवधान्यप्रियायै नमः। ॐ परब्रह्मणे नमः। ॐ भगवते नमः। ॐ भागवतप्रियायै नमः। ॐ मन्त्रमूर्तिने नमः। ॐ कलशरूपिण्यै नमः। ॐ प्रतिमारूपिण्यै नमः। ॐ मन्दरार्चितायै नमः। ॐ बकुलार्चितायै नमः। ॐ चम्पकप्रियायै नमः। ॐ मल्लिकामालिन्यै नमः। ॐ उग्ररूपिण्यै नमः। ॐ उग्रवदनायै नमः। ॐ ऊर्जितफलप्रदायै नमः। ॐ बिल्वप्रियायै नमः। ॐ रुण्डमालिन्यै नमः। ॐ घोरत्रियायै नमः। ॐ अघोरायै नमः। ॐ यज्ञप्रियायै नमः। ॐ यज्ञरूपिण्यै नमः। ॐ यज्ञफलप्रदे नमः। ॐ संज्ञायै नमः। ॐ अमृतायै नमः। ॐ आनन्ददायिन्यै नमः। ॐ सहनायै नमः। ॐ सुकोमालायै नमः। ॐ वल्लिकप्रियायै नमः। ॐ नागकुलोद्धारायै नमः। ॐ दुष्टशिक्षणायै नमः। ॐ शिष्टरक्षणधुरन्धरायै नमः। ॐ सुप्तलोचनायै नमः। ॐ शक्तिपीठवल्लभायै नमः। ॐ शक्तिपीठपूजितायै नमः। ॐ धर्मपालनायै नमः। ॐ धर्मकार्यायै नमः। ॐ भक्तजनलोलुपायै नमः। ॐ ज्योतिर्मयायै नमः। ॐ अग्न्यै नमः। ॐ निर्विकारायै नमः। ॐ निर्वादायै नमः। ॐ निर्जनस्थलवासितायै नमः। ॐ निर्वाणायै नमः। ॐ निजगुणसम्पन्ने नमः। ॐ चण्डियै नमः। ॐ चण्डिकेश्वरै नमः। ॐ चण्डिकयागप्रीतये नमः। ॐ चण्डिकायै नमः। ॐ विश्वरूपिण्यै नमः। ॐ विराटरूपिण्यै नमः। ॐ मङ्गलाधिष्ठात्र्यै नमः। ॐ नृपपूजितायै नमः। ॐ उदकोद्भवायै नमः। ॐ व्योमायै नमः। ॐ योगिन्यै नमः। ॐ योगमायै नमः। ॐ योगमार्गायै नमः। ॐ योगमार्गप्रसादिन्यै नमः। ॐ। योगप्रियायै नमः। ॐ नमस्कारप्रीतये नमः। ॐ चलनायै नमः। ॐ अकळङ्कचरितायै नमः। ॐ जाजिपुन्नगपुष्पार्चितायै नमः। ॐ किस्कालङ्कृते नमः। ॐ किस्कारभूषिते नमः। ॐ कुङ्कुमलेपिते नमः। ॐ वीर्यवर्धिन्यै नमः। ॐ वीर्यायै नमः। ॐ क्षिप्रवाहनायै नमः। ॐ सञ्जीविन्यै नमः। ॐ वल्यै नमः। ॐ ज्योतिषे नमः। ॐ ज्योतिष्यमार्गे नमः। ॐ ज्योतिप्रकाशिन्यै नमः। ॐ भूतभविष्यदर्शिन्यै नमः। ॐ दृगोच्चर्यै नमः। ॐ ईश्वर्यै नमः। ॐ विघ्नभग्नायै नमः। ॐ विघ्नहन्तायै नमः। ॐ लग्नपालिन्यै नमः। ॐ भारतीयै नमः। ॐ दारिद्र्यध्वंसिन्यै नमः। ॐ धनधान्यकर्यै नमः। ॐ त्रिकालज्ञानसम्पन्नायै नमः। ॐ कृष्णवर्णायै नमः। ॐ कलाराध्यायै नमः। ॐ कलाप्रियायै नमः। ॐ सुगन्धिन्यै नमः। ॐ विश्वाश्रयायै नमः। ॐ शुभप्रदायै नमः। ॐ संसारार्णायै नमः। ॐ परमानन्दजनन्यै नमः। ॐ परागायै नमः। ॐ गर्भवारिध्यै नमः। ॐ शुभलक्षणसम्पन्नायै नमः। ॐ रतिप्रियायै नमः। ॐ जप्यायै नमः। ॐ त्रिकालध्येयरूपिण्यै नमः। ॐ पञ्चशीर्षायै नमः। ॐ पञ्चमुखिये नमः। ॐ जगन्मात्रे नमः। ॐ सतीशार्चितायै नमः। ॐ शान्तायै नमः। ॐ शान्तिदायिन्यै नमः। ॐ मुक्तिप्रसादिन्यै नमः। ॐ षट्कुक्षिन्यै नमः। ॐ दोषनिवारणायै नमः। ॐ मनोन्मनै नमः। ॐ शशिप्रभायै नमः। ॐ आद्यन्तरहिते नमः। ॐ आदिशक्त्यै नमः। ॐ गोबुहितायै नमः। ॐ गोबुहिरण्यदायै नमः। ॐ रम्यायै नमः। ॐ श्रीपदायै नमः। ॐ सौन्दर्यै नमः। ॐ सङ्कटनाशनायै नमः। ॐ भक्तिमुक्तिफलप्रदायै नमः। ॐ मङ्गललायै नमः। ॐ वरदभयहस्तायै नमः। ॐ दीप्तायै नमः। ॐ दिगम्बरायै नमः। ॐ धनायै नमः। ॐ नानालङ्कारभूषितायै नमः। ॐ एकरूपायै नमः। ॐ चिद्रूपायै नमः। ॐ अनेकरूपायै नमः। ॐ हसन्मुखायै नमः। ॐ मन्दस्मितवदने नमः। ॐ नवमणिकिरीटधारिण्यै नमः। ॐ वज्रमणिहारे नमः। ॐ हरिनिवारणै नमः। ॐ मूलप्रकृते नमः। ॐ सनातने नमः। ॐ नित्यानित्यविवेचने नमः। ॐ शोकनाशिन्ये नमः। ॐ मोहविनाशिन्ये नमः। ॐ सौभाग्यप्रदे नमः। ॐ साधुसज्जनपरिपालकायै नमः। ॐ परमपावनायै नमः। ॐ प्रज्वलिनै नमः। ॐ तपोसिद्धे नमः। ॐ तपोलोकायै नमः। ॐ विदेहमुक्तिकैवल्यायै नमः। ॐ शाश्वतायै नमः। ॐ श्रद्धाभक्तिप्रदाने नमः। ॐ विभूत्यै नमः। ॐ आविर्भूत्यै नमः। ॐ श्रीयै नमः। ॐ गौरायै नमः। ॐ श्वेताम्बरधरे नमः। ॐ श्वेतवर्णे नमः। ॐ कामधेनुकल्पवृक्षायै नमः। ॐ सर्वार्थदात्रे नमः। ॐ पूर्णायै नमः। ॐ अपूर्णगोचरायै नमः। ॐ मार्ताण्डनयनायै नमः। ॐ श्रेष्ठधर्मायै नमः। ॐ श्रेष्ठायै नमः। ॐ आत्मवन्दितायै नमः। ॐ कपालहस्तायै नमः। ॐ छिन्नमस्तायै नमः। ॐ स्वरुधिरपानायै नमः। ॐ अनर्घायै नमः। ॐ पुण्यदायै नमः। ॐ पुण्यरूपिण्यै नमः। ॐ पापकूपविनाशिन्यै नमः। ॐ शुभवार्तायै नमः। ॐ मृडान्यै नमः। ॐ विशारदायै नमः। ॐ विद्यादात्रै नमः। ॐ त्रिलोक्यै नमः। ॐ अष्टदशाशक्तिपीठवासिन्यै नमः। ॐ श्रीशक्तिपीठविलासिन्यै नमः। ॐ रात्रिसञ्चारिण्यै नमः। ॐ नूपुरनादसंयुतायै नमः। ॐ घण्टानादप्रियायै नमः। ॐ चित्तचञ्चलनाशनायै नमः। ॐ सर्वज्ञायै नमः। ॐ चित्राङ्ग्यै नमः। ॐ विचित्राङ्ग्यै नमः। ॐ षोडशकलायै नमः। ॐ चतुर्दशाविद्यायै नमः। ॐ सर्वविद्यायै नमः। ॐ स्वदायै नमः। ॐ जलाञ्जलिसन्तुष्टायै नमः। ॐ अञ्जलिप्रियायै नमः। ॐ सुधासंस्थायै नमः। ॐ शुद्धवस्त्रायै नमः। ॐ शुद्धचरितायै नमः। ॐ सत्यवत्सलायै नमः। ॐ खगकुलवन्दितायै नमः। ॐ खगसुप्रभातायै नमः। ॐ नित्यरविवन्दितायै नमः। ॐ शशितारासेवितायै नमः। ॐ नयनमनोहर्यै नमः। ॐ दशहस्तायै नमः। ॐ सहस्रचरितायै नमः। ॐ अव्ययायै नमः। ॐ सर्वमन्त्रदये नमः। ॐ तन्त्रविद्यायै नमः। ॐ शत्रुसंहृते नमः। ॐ श्रीमत्सिंहासनैश्वर्यै नमः। ॐ बिन्दुचक्रैकनिलयायै नमः। ॐ भक्तिगण्यायै नमः। ॐ श्रीमहादेवायै नमः। ॐ भक्तिसेव्यायै नमः। ॐ बिम्बोष्टयै नमः। ॐ अपराजितायै नमः। ॐ दीनरक्षिणै नमः। ॐ तनुमध्यायै नमः। ॐ धनधान्याभिवृद्धिदायै नमः। ॐ निष्कल्मषहृदयनिवासिन्यै नमः। ॐ भक्तवाञ्छितप्रदायै नमः। ॐ अरण्यै नमः। ॐ अरण्यवासिन्यै नमः। ॐ अरण्यरोधननिवारण्यै नमः। ॐ काननस्मिते नमः। ॐ वनदुर्गायै नमः। ॐ वनमालिन्यै नमः। ॐ कल्पलतिकायै नमः। ॐ एकाक्षर्यै नमः। ॐ औदार्यादिप्रदायै नमः। ॐ गूढार्थबोधिन्यै नमः। ॐ गूढमन्त्रविलासिन्यै नमः। ॐ गूढविद्यायै नमः। ॐ गुह्यायै नमः। ॐ लक्षघोषाम्बायै नमः। ॐ ऐश्वर्यफलदायिन्यै नमः। ॐ भूतेश्वर्यै नमः। भीतिबाधविनाशिन्यै नमः। ॐ लक्ष्यार्थरूपायै नमः। ॐ शाकायै नमः। ॐ विशाखायै नमः। ॐ अम्बिकायै नमः। ॐ उत्पादित्यविनिर्मुक्तायै नमः। ॐ सर्वलभ्यायै नमः। ॐ समस्तप्राणिनिलयायै नमः। ॐ ईषणत्रयनिर्मुक्तायै नमः। ॐ वरदायिन्यै नमः। ॐ मेरुवासिन्यै नमः। ॐ प्रकृतिसौन्दर्यस्वादिन्यै नमः। ॐ छायायै नमः। ॐ छन्दोमयायै नमः। ॐ गायक्यै नमः। ॐ धारासुरार्चितायै नमः। ॐ हतराक्षसै नमः। ॐ वरोराहायै नमः। ॐ हरिद्रप्रियायै नमः। ॐ हरिद्रलेपितवदनायै नमः। ॐ हरिद्रार्चितविग्रहायै नमः। ॐ अभिषेकप्रियायै नमः। ॐ मधुवृतायै नमः। ॐ पीतायै नमः। ॐ पीताम्बरधरायै नमः। ॐ विश्वासायै नमः। ॐ मनप्रार्थनसन्तुष्टायै नमः। ॐ वैष्णव्यै नमः। ॐ साक्षिभूतायै नमः। ॐ त्रिशूलिन्यै नमः। ॐ घृतायै नमः। ॐ घृतदीप्तिप्रियायै नमः। ॐ नैवेद्यप्रियायै नमः। ॐ सर्वोपद्रनिवारिण्यै नमः। ॐ प्रसन्नाक्ष्यै नमः। ॐ यशस्विन्यै नमः। ॐ उदराङ्गायै नमः। ॐ चन्द्ररूपायै नमः। ॐ शीतलायै नमः। ॐ अशोकायै नमः। ॐ धूमप्रियायै नमः। ॐ धूमरूपायै नमः। ॐ मात्सर्यनाशिन्यै नमः। ॐ धर्मश्रियै नमः। ॐ नित्यकल्याणरूपायै नमः। ॐ भयङ्कर्यै नमः। ॐ अरुणरूपायै नमः। ॐ महारूपायै नमः। ॐ ज्योतिरूपायै नमः। ॐ वररूपायै नमः। ॐ इच्छाशक्तिप्रदात्र्यै नमः। ॐ ॐ क्रियाशक्तिदात्र्यै नमः। ॐ ज्ञानशक्तिप्रज्वलन्यै नमः। ॐ मुण्डमालिन्यै नमः। ॐ रुण्डमालाधारिण्यै नमः। ॐ मायाङ्ग्यै नमः। ॐ माताङ्ग्यै नमः। ॐ कामरूपिण्यै नमः। ॐ सुमङ्गलायै नमः। ॐ हरिप्रियायै नमः। ॐ सिद्धिमातायै नमः। ॐ पद्मवर्णायै नमः। ॐ अगम्यगम्यवाहिन्यै नमः। ॐ मन्त्रशक्त्यै नमः। ॐ पारायणप्रियै नमः। ॐ त्रिपुरसुन्दर्यै नमः। ॐ सेनायै नमः। ॐ महासेनायै नमः। ॐ मोक्षदायै नमः। ॐ सुखदायै नमः। ॐ धनदायै नमः। ॐ पुत्रपौत्रदायै नमः। ॐ पुत्रिपौत्रिप्रदायै नमः। ॐ अघोराचरसन्तुष्टायै नमः। ॐ अघोराचरमुण्डितायै नमः। ॐ अघोरमन्त्रसम्प्रीतायै नमः। ॐ अघोरमन्त्रपूजितायै नमः। ॐ अघोरहवनहव्यसेवितायै नमः। ॐ शूर्पधारिण्यै नमः। ॐ दीर्घोदैर्यै नमः। ॐ दीर्घरवे नमः। ॐ दीर्घाङ्गै नमः। ॐ दीर्घमस्तकयै नमः। ॐ घोररवे नमः। ॐ क्रूरकालस्वरूपे नमः। ॐ कालचक्रप्रवर्तिने नमः। ॐ विवर्णये नमः। ॐ दुष्टविध्वंसकारण्यै नमः। ॐ चण्डवेगे नमः। ॐ चित्ररूपिण्यै नमः। ॐ कृष्णकपर्दिन्यै नमः। ॐ कलिकल्मषनाशिन्यै नमः। ॐ महाकालस्वरूपे नमः। ॐ महाकालप्रपूजितायै नमः। ॐ महासङ्कटनाशिन्यै नमः। ॐ भक्तशत्रुविनाशिन्यै नमः। ॐ त्रिलोकेश्यै नमः। ॐ त्रिकालज्ञै नमः। ॐ भक्तभव्यप्रदे नमः। ॐ तमयै नमः। ॐ काष्ठायै नमः। ॐ विधायिन्यै नमः। ॐ षडारिसंहारिण्यै नमः। ॐ हास्यलास्यविहारिण्यै नमः। ॐ क्षीरपानप्रहर्षितायै नमः। ॐ क्षीराभिषेकप्रीतायै नमः। ॐ क्षीरान्नप्रियायै नमः। ॐ गुडान्नभुञ्जनायै नमः। ॐ महाजिह्वायै नमः। ॐ महादृंष्ट्रायै नमः। ॐ महाज्योतिषे नमः। ॐ महाबीजायै नमः। ॐ महापातकनाशिन्यै नमः। ॐ यज्ञरक्षकायै नमः। ॐ हृत्पद्मस्थायै नमः। ॐ त्रैदायै नमः। ॐ पूर्णपीठनिवासिन्यै नमः। ॐ रजोरूपायै नमः। ॐ रजोगुणसमुद्भावै नमः। ॐ तमसप्रियायै नमः। ॐ तमस्यै नमः। ॐ तामसगुणसमुद्भावयै नमः। ॐ तामसरूपायै नमः। ॐ सत्त्वायै नमः। ॐ सात्विकगुणसमुद्भावायै नमः। ॐ सात्विकरूपायै नमः। ॐ द्युतायै नमः। ॐ महाद्युतायै नमः। ॐ अपर्णायै नमः। ॐ गुह्यतत्त्वायै नमः। ॐ गहनायै नमः। ॐ कुतूहलायै नमः। ॐ सहस्रभुजायै नमः। ॐ यज्ञसारये नमः। ॐ तपस्सारये नमः। ॐ धर्मसारये नमः। ॐ स्तम्भिन्यै नमः। ॐ स्तम्भनशमन्यै नमः। ॐ स्तम्भनप्रयोगनिवारण्यै नमः। ॐ ज्ञानमुद्रायै नमः। ॐ महामुद्रायै नमः। ॐ जपमुद्रायै नमः। ॐ योगमुद्रायै नमः। ॐ भक्तिगम्यायै नमः। ॐ वज्रदण्डिन्यै नमः। ॐ दुःखदुःस्वप्ननाशिन्यै नमः। ॐ घोराग्निदाहशमन्यै नमः। ॐ महापरधरशिग्न्यै नमः। ॐ जरामरणवर्जितायै नमः। ॐ वामाचारभेदिन्यै नमः। ॐ दशादिक्परिपालनायै नमः। ॐ शीलायै नमः। ॐ शीलस्तायै नमः। ॐ शीलप्रदायिन्यै नमः। ॐ शीलपालिन्यै नमः। ॐ विश्वयोनियै नमः। ॐ महायोनियै नमः। ॐ कर्मयोनियै नमः। ॐ रोगशमन्यै नमः। ॐ पशुपाशविनाशिन्यै नमः। ॐ ज्योत्स्नायै नमः। ॐ विश्वचक्षुषे नमः। ॐ उन्मादिन्यै नमः। ॐ परञ्ज्योतियै नमः। ॐ परं ज्योतिस्वरूपिण्यै नमः। ॐ परमात्मिकायै नमः। ॐ सर्वस्तम्भनकारिण्यै नमः। ॐ सर्ववशकर्यै नमः। ॐ त्रिदशायै नमः। ॐ दशदशायै नमः। ॐ ध्रुवायै नमः। ॐ कपर्दिन्यै नमः। ॐ दानप्रियायै नमः। ॐ कीर्तिप्रदायै नमः। ॐ कीर्त्यै नमः। ॐ महायोग्यै नमः। ॐ आदिभूतायै नमः। ॐ आद्यप्रदायिन्यै नमः। ॐ आध्यात्ममार्गे नमः। ॐ आध्यात्मबोधे नमः। ॐ धर्मिष्ठायै नमः। ॐ धर्मचारिण्यै नमः। ॐ कारुण्यामृतवर्षिण्यै नमः। ॐ षष्ठस्वरूपिण्यै नमः। ॐ अष्टस्वरूपिण्यै नमः। ॐ मायायै नमः। ॐ सिद्धयोगिन्यै नमः। ॐ प्रत्यक्षायै नमः। ॐ पारायै नमः। ॐ सारायै नमः। ॐ प्रत्यङ्गिरायै नमः। ॐ शुद्धसत्त्वस्वरूपायै नमः। ॐ शुद्धचरितायै नमः। ॐ कात्यायिन्यै नमः। ॐ हिंसाक्रोधवर्जितायै नमः। ॐ नित्यानन्ददायै नमः। ॐ सौन्दर्यरत्नकर्यै नमः। ॐ वारह्यै नमः। ॐ योगानन्ददायै नमः। ॐ वरनिधियै नमः। ॐ रिपुक्षयमयायै नमः। ॐ धर्मनिष्ठायै नमः। ॐ निगमार्थगोचर्यै नमः। ॐ मोक्षद्वारायै नमः। ॐ मोक्षद्वारकपाटपाटनकर्यै नमः। ॐ ब्रह्माण्डपालिन्यै नमः। ॐ अण्डपिण्डब्रह्माण्डरक्षकायै नमः। ॐ लीलानाटकसूत्रखेदनायै नमः। ॐ विज्ञानदीपाङ्कुरायै नमः। ॐ अन्नब्रह्मायै नमः। ॐ अन्नदानायै नमः। ॐ नित्यान्नदानैश्वर्यै नमः। ॐ सदाशुभकर्यै नमः। ॐ त्रिजलैश्वर्यै नमः। ॐ त्रिलहर्यै नमः। ॐ अरिक्षान्तसमस्तवर्णकर्यै नमः। ॐ सोमांशुबिम्बाधर्यै नमः। ॐ क्षात्रतृणङ्कर्यै नमः। ॐ त्रिभुवनतारिण्यै नमः। ॐ कृपामयै नमः। ॐ पतितोद्धारिण्यै नमः। ॐ पतिहारिण्यै नमः। ॐ पतितपावन्यै नमः। ॐ ॐ पातकनिवारण्यै नमः। ॐ नरकनिवारण्यै नमः। ॐ इन्द्रमुकुटमणिराजितचरणायै नमः। ॐ रोगशोकतापपापहरे नमः। ॐ महाघोरायै नमः। ॐ श्मशानालयायै नमः। ॐ गृहसदनायै नमः। ॐ मुनिहृदयनिवासिन्यै नमः। ॐ आद्यै नमः। ॐ अनाद्यै नमः। ॐ सुराध्यै नमः। ॐ भवाब्ध्यै नमः। ॐ भवाद्यै नमः। ॐ भावाद्यै नमः। ॐ जगन्मोहिन्यै नमः। ॐ शत्रुसंहारिण्यै नमः। ॐ उच्चाटनायै नमः। ॐ प्रेत उच्चाटनाय नमः। ॐ बाध उच्चाटनाय नमः। ॐ वामप्रयोग उच्चाटनाय नमः। ॐ स्वर्गदात्र्यै नमः। ॐ कल्पवल्ल्यै नमः। ॐ सुभक्ता अनुरत्यै नमः। ॐ जपध्यानपूजप्रियायै नमः। ॐ शरश्चन्द्रकोटिप्रभापुञ्जायै नमः। ॐ महामेघकाळ्यै नमः। ॐ महागुप्तभावायै नमः। ॐ विश्वघौघनिवारिण्यै नमः। ॐ विश्वाम्भर्यै नमः। ॐ क्षीराब्धिहृदये नमः। ॐ वारिराशिनिलयायै नमः। ॐ जगज्जात्र्यै नमः। ॐ स्थितिसंहारकारिण्यै नमः। ॐ कर्पूराघृत आरतिप्रियायै नमः। ॐ महामेधायै नमः। ॐ गुणत्रयविभाविन्यै नमः। ॐ महास्मृत्यै नमः। ॐ दारुण्यै नमः। ॐ कारुण्यै नमः। ॐ चापहस्ते नमः। ॐ घोरगदाधरे नमः। ॐ बाणाभुशुण्डिपरिगायुधधारे नमः। ॐ अतिसुन्दर्यै नमः। ॐ स्वरुधारायै नमः। ॐ प्रत्यङ्गिहवनप्रीतायै नमः। ॐ समयायै नमः। ॐ दशमहाविद्यायै नमः। ॐ भवजनहरायै नमः। ॐ स्वर्गापवर्गप्रदे नमः। ॐ शरणागतकारुण्यै नमः। ॐ वश्यै नमः। ॐ विघ्नौघसम्भेदिन्यै नमः। ॐ रिपुरुण्डभेदिन्यै नमः। ॐ योषाकर्षणकारिण्यै नमः। ॐ दुष्टनिग्रहायै नमः। ॐ धूम्रवर्णायै नमः। ॐ त्रय्ये नमः। ॐ त्रिशक्त्यै नमः। ॐ गुणागुणवर्धिन्यै नमः। ॐ खट्वाङ्गधारिण्यै नमः। ॐ खर्वखण्डिन्यै नमः। ॐ घूर्णताक्ष्यै नमः। ॐ छिन्नसमस्तस्वरूपिण्यै नमः। ॐ तारास्वरूपिण्यै नमः। ॐ नाट्यप्रियायै नमः। ॐ बलिपूज्यां प्रियायै नमः। ॐ यन्त्रनिवासिन्यै नमः। ॐ यन्त्रप्रकाशिन्यै नमः। ॐ श्रीचक्रवासिन्यै नमः। ॐ बकुलसुवासनगम्यायै नमः। ॐ बगलरूपिण्यै नमः। ॐ भव्यरूपे नमः। ॐ दिव्यमूर्ते नमः। ॐ श्यामलाङ्गिने नमः। ॐ तौळवदेशविराजितायै नमः। ॐ वाक्सिद्धिदायै नमः। ॐ विशुद्धचक्रनिलयायै नमः। ॐ कर्पूरप्रियायै नमः। ॐ कर्पूराङ्ग्यै नमः। ॐ सर्वाभरणभूषितायै नमः। ॐ गूढकुल्फायै नमः। ॐ कुण्डलिन्यै नमः। ॐ भद्रमूर्त्यै नमः। ॐ श्री शारदातनयाराध्यायै नमः। ॐ शान्तिमत्यै नमः। ॐ निर्लेपायै नमः। ॐ आधारायै नमः। ॐ निराधारायै नमः। ॐ निष्कामायै नमः। ॐ निरीश्वरायै नमः। ॐ पापनाशिन्यै नमः। ॐ दुर्लभायै नमः। ॐ दुःखहन्त्यै नमः। ॐ दुराचारशमन्यै नमः। ॐ दोषवर्जितायै नमः। ॐ सान्द्रकरुणायै नमः। ॐ निःसंशयायै नमः। ॐ भवनाशिन्यै नमः। ॐ मृत्युमथिन्यै नमः। ॐ श्वासदायिन्यै नमः। ॐ महातन्त्रायै नमः। ॐ महामन्त्रायै नमः। ॐ महायन्त्रायै नमः। ॐ जागिरिण्यै नमः। ॐ रौद्ररूपायै नमः। ॐ हृदयायै नमः। ॐ राजराजार्चितायै नमः। ॐ करुणारससागरायै नमः। ॐ क्षेत्रेश्यै नमः। ॐ क्षेत्रस्वरूपायै नमः। ॐ क्षेत्रज्ञायै नमः। ॐ क्षेत्रज्ञपालिन्यै नमः। ॐ विजयायै नमः। ॐ शूर्पणखायै नमः। ॐ मांसनिष्ठायै नमः। ॐ हेमवर्णायै नमः। ॐ माङ्गल्यधारिण्यै नमः। ॐ वृषरूढायै नमः। ॐ शिवात्मिकायै नमः। ॐ मणिपुराब्जनिलयायै नमः। ॐ स्वादिष्टनाम्बुजगतायै नमः। ॐ गूढान्नप्रीतमानसायै नमः। ॐ फलहारप्रियायै नमः। ॐ कदळीफलप्रियायै नमः। ॐ अतिगर्वितायै नमः। ॐ सहनाशीलायै नमः। ॐ क्षमयाधरित्र्यै नमः। ॐ अचिन्त्यरूपायै नमः। ॐ युगन्धरायै नमः। ॐ बलिप्रियायै नमः। ॐ श्रीचक्रपीठनिवेशितनिजाश्रितायै नमः। ॐ गुरुप्रियायै नमः। ॐ गुरुमण्डलरूपिण्यै नमः। ॐ नामपारायणप्रीतायै नमः। ॐ पापारण्यदवनालायै नमः। ॐ जपापुष्पनिभाकृते नमः। ॐ जपाञ्जलिप्रीतायै नमः। ॐ काव्यकलायै नमः। ॐ परममन्त्रविभेदिन्यै नमः। ॐ भक्तमानसहंसिकायै नमः। ॐ बिन्दुतर्पणसन्तुष्टायै नमः। ॐ कामसञ्जीविन्यै नमः। ॐ सर्वसाक्षिण्यै नमः। ॐ सर्वगुणवर्जितायै नमः। ॐ हविर्भोक्त्यै नमः। ॐ श्रीशामनोविलासिन्यै नमः। ॐ श्रीशाप्रियायै नमः। ॐ श्रीशारदायै नमः। ॐ श्रीशवासविपूजितायै नमः। ॐ सद्गतिदायिन्यै नमः। ॐ दैत्यहन्त्र्यै नमः। ॐ लयकर्यै नमः। ॐ सदा पूर्णेश्वर्यै नमः। ॐ अष्टलक्ष्म्यै नमः। ॐ अष्टलक्ष्मीस्वरूपिण्यै नमः। ॐ वसुदैव कुटुम्बायै नमः। ॐ सुषुम्नाख्यायै नमः। ॐ वाग्देव्यै नमः। ॐ ध्यानप्रियायै नमः। ॐ मानसपूजसन्तुष्टायै नमः। ॐ पञ्चामृताभिषेकप्रीतायै नमः। ॐ लोकाम्बिकायै नमः। ॐ भ्रमराम्बिकायै नमः। ॐ दिव्यात्मिकायै नमः। ॐ महिमान्वितायै नमः। ॐ महामहिमान्वितायै नमः। ॐ भवताराण्यै नमः। ॐ श्रीदुर्गाशक्त्यै नमः। ॐ वरगुणपूर्णायै नमः। ॐ रुद्राम्बिकायै नमः। ॐ भक्तभीतिभञ्जनायै नमः। ॐ वीणाधारिण्यै नमः। ॐ पुस्तकग्रन्थहस्ते नमः। ॐ कलशकण्टकै नमः। ॐ आरूढरूपिण्यै नमः। ॐ ब्रह्मकाळ्यै नमः। ॐ विष्णुकाळ्यै नमः। ॐ भैरविभूतङ्काळ्यै नमः। ॐ स्त्रीलोकङ्काळ्यै नमः। ॐ मृगहसने नमः। ॐ वीरशक्त्यै नमः। ॐ काटेर्यै नमः। ॐ रक्तकाटेर्यै नमः। ॐ नीलकाटेर्यै नमः। ॐ उग्रकाटेर्यै नमः। ॐ आदिकाटेर्यै नमः। ॐ सर्वग्रहोच्चाटनायै नमः। ॐ विनोदशक्त्यै नमः। ॐ निग्रहशक्त्यै नमः। ॐ सकलकार्यविनोदिन्यै नमः। ॐ घोरावतारायै नमः। ॐ शास्त्रवेदप्रदायै नमः। ॐ सर्वशास्त्रबलिप्रियायै नमः। ॐ रक्तपान्यै नमः। ॐ शास्त्रपानयै नमः। ॐ सत्यात्मयै नमः। ॐ सर्वशास्त्रधारमूर्तयै नमः। ॐ कालिकपालियै नमः। ॐ वैष्णोदेव्यै नमः। ॐ शत्रुरक्तमांसभक्षिण्यै नमः। ॐ सकलविषच्छेदिन्यै नमः। ॐ धनुशास्त्रविनोदिन्यै नमः। ॐ भृङ्गेश्वर्यै नमः। ॐ नरमृगवज्रपञ्चकदारिण्यै नमः। ॐ त्रिपुरभयङ्करिण्यै नमः। ॐ सर्वशूलनिवारिण्यै नमः। ॐ कुटिलदानवशिक्षकारण्यै नमः। ॐ रुद्रावतारेश्वर्यै नमः। ॐ रथरुद्रात्मयै नमः। ॐ पञ्चभूतेश्वर्यै नमः। ॐ कालभद्र्यै नमः। ॐ सुमुखायै नमः। ॐ सर्वभूतबाधादूरिण्यै नमः। ॐ शूलिनिहवनप्रीतायै नमः। ॐ क्षेत्रपालिन्यै नमः। ॐ कालोत्तरोत्तरायै नमः। ॐ विश्वविजृम्भणीयै नमः। ॐ स्वर्णालङ्कृतभूषितायै नमः। ॐ जगद्वन्द्यै नमः। ॐ प्रकरकलनाकल्पवल्यै नमः। ॐ अनन्तशक्त्यै नमः। ॐ मायाधरायै नमः। ॐ चोराग्न्यै नमः। ॐ चोरभीतिहारिण्यै नमः। ॐ तस्करभयविमुक्तायै नमः। ॐ तस्करशिक्षायै नमः। ॐ सर्वभूतापहारिण्यै नमः। ॐ मोक्षमङ्गलदायिन्यै नमः। ॐ मङ्गलवारप्रियायै नमः। ॐ शुक्रवासरपूजनायै नमः। ॐ श्रीं ह्रीं क्लीं ऐं बीजायै नमः। ॐ ऐङ्कर्यै नमः। ॐ श्रीङ्कर्यै नमः। ॐ श्रीशायै नमः। ॐ विद्वत्त्रितायै नमः। ॐ विद्वत्त्रदायै नमः। ॐ व्यक्तमूर्तायै नमः। ॐ अमूर्तिकायै नमः। ॐ त्रयमूर्तिस्वरूपिण्यै नमः। ॐ सर्वतीर्थात्मिकायै नमः। ॐ सर्वमन्त्रात्मिकायै नमः। ॐ सर्वयन्त्रात्मिकायै नमः। ॐ सर्वतत्त्वात्मिकायै नमः। ॐ सर्वमुद्रात्मिकायै नमः। ॐ सर्वपीठात्मिकायै नमः। ॐ सर्वशक्त्यात्मिकायै नमः। ॐ सर्वचक्रात्मिकायै नमः। ॐ सर्ववर्णात्मिकायै नमः। ॐ सर्वविद्यात्मिकायै नमः। ॐ सर्वयोगात्मिकायै नमः। ॐ सर्वनादात्मिकायै नमः। ॐ सर्वशब्दात्मिकायै नमः। ॐ सर्वविश्वात्मिकायै नमः। ॐ सर्वदीक्षात्मिकायै नमः। ॐ सर्वसर्वात्मिकायै नमः। ॐ जगन्मातृकायै नमः। ॐ अनघायै नमः। ॐ आह्लादजनन्यै नमः। ॐ श्रीचक्रपीठसुरपूजितायै नमः। ॐ दीपधूपारतिप्रियायै नमः। ॐ तोयप्रोक्षणसन्तुष्टायै नमः। ॐ श्रीचक्रपीठविराजितायै नमः। ॐ पञ्चहवनसन्तुष्टायै नमः। ॐ भस्मप्रसादिन्यै नमः। ॐ चित्तभ्रमणदूरे नमः। ॐ व्याधिनिर्मुक्ते नमः। ॐ श्रीभगवती धूमावती शक्तिदुर्गा महाकाल्यै नमः। नमः नमः। ॐ श्रीज्योतिर्मयी शक्तिदुर्गायै नमो नमः। इति श्री श्रीशावासविकृत ॐ श्री शक्तिपीठं श्री ज्योतिर्मयी शक्तिदुर्गा महाकाली सहस्रनामावली सम्पूर्णम्। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। शान्तिः शान्तिः शान्तिः।